पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षि विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि संनधत्स्व पद्मानने पद्म उरु पद्माक्षि पद्मसंभवे तन्मे भजस पद्माक्षि येन सौख्यं लभाम्यहम् अश्वदायि गोदायि धनायि महाधने धनं मे च सतां देवी सर्वकामाश्च देहि मे पुत्र पौत्र धनं धान्यं हस्तशाश्वतरीरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनम् अग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनम् इन्द्रो बृहस्पतिर्वरुणो धनमस्विना वैनतेय सोमं पिबतु वृद्धः सोमं धनस्य सोमेनो मह्यं ददातु सोमिना न क्रोधो न च मात्सर्यं न लोभो न शुभामते भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तजापिनां सरसजनलये सरोजहस्ते धवलतरां सुखगन्धमाल्यशोभे भगवते हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यं विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं भूमिं नमां अच्युतवल्लभां महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् आनन्दकर्दमा श्रीदश्च कलित इत विश्रुतः ऋषयः श्रियः पुत्राश्च श्रीदेवीर्देवतामता ऋणरोगादिदारिद्र्य पापच्युतपमृत्तव भयशोकमनस्तापा नश्यन्तु मम सर्वदा श्रीर्वर्चस्वम् आयुष्यम् आरोग्यम् आविदाच्छो भवानं महीयते धनं धान्यं पशुं बहुपुत्रलाभं सत्संवत्सरं दीर्घम् आयुः। ॐ श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः।